श्रीगणेशपञ्चरत्नम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेभदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं जरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् कान्तिमन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदयतरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं चिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योन्वहं प्रजल्पतिप्रभातके हृदि स्मरं गणेश्वरम् नरोगतामघोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति योचिरात् इति शङ्कराचार्यविरचितं श्रीमहागणेशपञ्चरत्नं सम्पूर्णम्।